ओम कर्मणे वां कर्मणे कर्मणे वां देवेभ्यो वां कर्मणे वां देवेभ्यः वां देवेभ्यः शकेयं देवेभ्यो वां देवेभ्यः शकेयं देवेभ्यः शकेयं वैशाख शकेयं देवेभ्यः शकेयं वैशाखं शकेयं वैशाख शकेयं वैशाखत्वा वैशाख शकेयं वैशाखत्वा वैशाखत्वा प्रत्युष्टं त्वा वैशाखत्वा प्रत्युष्टं त्वा प्रत्युष्टकं रक्षः प्रत्युष्टं त्वा प्रत्युष्टकं रक्षः प्रत्युष्टकं रक्षः प्रत्युष्टं रक्षः प्रत्युष्टा रक्षः प्रत्युष्टकं रक्षः प्रत्युष्टमिति प्रदे उष्टं रक्षः प्रत्युष्टा रक्षः प्रत्युष्टा अरातयो प्रत्युष्टा रक्षः प्रत्युष्टा अरातयः प्रत्युष्टा अरातयो प्रत्युष्टा अरातयो झूररातयः प्रत्युष्टा अरातयो झूः प्रत्युष्टा इति प्रदे उष्टाः अरातयो झोररातयो झोरस्य झोररातयो झोरसे झोरस्य झोरसे झोर्वा झोरसे झोर्वा अस्य झोर्वा अस्य झोर्वन्तं झोर्वा अस्य झोर्वन्तं झोर्वन्तं झोर्वा झोर्वन्तं झोर्वतं योगस्तं झोर्वतं यः तयोगस्तं तयोस्मान् यस्तं तयोस्मान् यो अस्मान् झोर्वत्यस्मान् यो अस्मान् झोर्वते अस्मान् झोर्वत्यस्मान् झोर्वति तं झोर्वत्यस्मान् झोर्वति तं झोर्वति तं झोर्वति तं झोर्वति तं झोर्वां तं झोर्वतं तं झोर्वयं तं झोर्वयं झोर्वयं भगं झोर्वयं झोर्वामो भगं झोर्वामः भगं झोर्वामो भगं झोर्वामस्पं झोर्वामो भगं झोर्वामस्पं झोर्वामस्पं देवानां पं झोर्वामस्पं देवानां पं देवानामस्यसि देवानामस्यसि देवानामस्य सस्नितमसि देवानामस्य सस्नितमम् आस्य सस्नितमस्यसि सस्नितमं पप्रितमं सस्नितमस्यसि सस्नितमं पप्रितमं सस्नितमं पप्रितमं जुष्टतमं पप्रितमं जुष्टतमं सस्नितममिति सस्नितमं पप्रितमं जुष्टतमं पप्रितमं जुष्टतमं मह्नितमं जुष्टतमं पप्रितमं जुष्टतमं मह्नितमं पप्रितममिति पप्रीतमं जुष्टतमं मह्नितमं जुष्टतमं मह्नितमं देवहूतमं मह्नितमं जुष्टतमं मह्नितमं देवहूतमं जुष्टतममिति जुष्टतमं मह्नितमं देवहूतमं मह्नितमं देवहूतमं मह्नितमं मह्नितमं देवहूतमं मह्नितमं देवहूतमं अकृतं देवहूतमं मह्नितमं देवहूतमं अकृतं मह्नितममिति मह्नितमं देवहूतमं अकृतं देवहूतमं अकृतमस्य कृतं देवहूतमं अकृतमसे देवहूतममिति देवहूतमं अकृतमस्य कृतमस्य हविर्धानमस्य कृतमस्य हविर्धानम् अस्य हविर्धानमस्य हविर्धानं दृगं हस्व हविर्धानमस्य हविर्धानं दृगं हस्व हविर्धानं दृगं हस्व हविर्धानं दृगं हस्व माम दृगं हस्व हविर्धानं दृगं हस्व मा दृगं हस्व माम हविर्धानमिति हविः धानं दृगं हस्व मामा दृगं हस्व मा ह्वा मा दृगं हस्व मा ह्वा आहा माह्वा अर्ह्वार मामा ह्वा अर् मित्रस्य ह्वार मामा ह्वा अर् मित्रस्यां
ह्वार मित्रस्य ह्वार मित्रस्य त्वा मित्रस्य ह्वार मित्रस्य त्वा मित्रस्य त्वा चक्षुषा त्वा मित्रस्य त्वा चक्षुषा त्वा चक्षुषा प्रचक्षुषा त्वा चक्षुषा चक्षुषा प्रेक्ष ईक्षे प्रचक्षुषा चक्षुषा प्रेक्ष ईक्षे प्रप्रेक्षे मामेक्षे प्रप्रेक्षे मा ईक्षे मामेक्ष ईक्षे मा भेर्मेक्ष ईक्षे मा भेः मा भेर् मा भेर् मासकं सम्मा भेर् मासकं सम्मा संविच्छा सम्मा संविच्छाः संविच्छा सकं संविच्छा मा विच्छा सकं संविच्छा मा विच्छा मा त्वा मा विच्छा मा त्वा हेगं शिशं त्वा मा त्वा हेगं शिशं त्वा हेगं शिशं त्वा हेगं शिशं मुरोर् हेगं शिशं त्वा हेगं शिशं मुरु हरिः ओम्।